रोचते शङ्ककैः अच्छाचैरपि शीतलैः सुमधुरैः तीर्थोपनीतजलैः शान्त्यापादितवारिमूर्तिमनगं देवं जिनं स्नापयः। ॐ ह्रीं श्रीं क्लीं ऐं रमंशस्त्रैलोक्य स्वामी नमः। दिव्या पवित्रतरजलाभिषेकं करोमि स्वाहा। यज्ञानादिमहत्त्वं निर्जित महत्त्वाकाशमित्याभासं विसंचति शङ्ककैः अच्छाचैरपि शीतलैः सुमधुरैः तीर्थोपनीतजलैः शान्त्यापादितवारिमूर्तिमनगं देवं जिनं स्नापयः। ॐ ह्रीं श्रीं क्लीं ऐं रमंशस्त्रैलोक्य स्वामी नमः। दिव्या पवित्रतरजलाभिषेकं करोमि स्वाहा। जलचन्दन अक्षता पुष्पचरुदीपा जलगन्धाक्षत पुष्पा चरुदीपधूपा आकृष्टतं मम सकैरसदृशं देवस्य सेवाकृतेः मत्वेतीतं स्नापयति क्षीराम्बुराशिद्रव्यम् इत्युद्भावितशङ्कनैर्बहुषु वै क्षीरैजिनं स्नापये। ॐ ह्रीं श्रीं क्लीं ऐं रमंशस्त्रैलोक्य स्वामी नमः। दिव्या क्षीराभिषेकं करोमि स्वाहा। आकृष्टतं ममस्य कै रसदृशं देवस्य सेवाकृतैः मत्वेति तं स्नापयति क्षीराम्बुराशिद्रव्यम् इत्युद्भावितशङ्कनैर्बहुषु वै क्षीरैजिनं स्नापये। कृष्णा गुरुसल्लवङ्ग निसाक्षतानावधूल्यचूर्णै शालीयचूर्णै हरिचन्दनाद्रै दुर्तये जिनं स्नापये। आहार्यस्फुटसौरभामलससिद्धिकामोदिभिः श्रीकण्डाक्षतपुष्पैः हव्यैः मर्गं दीपैः सधूपैः फलैः अर्घ्यघातिघातविघातपुष्पैः। ॐ ह्रीं श्रीं क्लीं ऐं रमंशस्त्रैलोक्यस्वामी नमः। दिव्या अर्घ्यं निर्वपामिति स्वाहा। मध्यस्थापितचारुभूषित बृहत्कुम्भीयगन्धं वसां सौरभ्यारुतचञ्चरीकनिश्चैः पङ्कापनदोक्षमं गङ्गाम्यामरयोपमेनं जगतां जिनं स्नापये। ॐ ह्रीं श्रीं क्लीं ऐं रमंशस्त्रैलोक्य स्वामी नमः। दिव्या गन्धाभिषेकं करोमि स्वाहा। अर्हते भगवते श्रीमते हंसस्त्रैलोक्य स्वामी नमः। दिव्या श्वेतछत्रत्रय स्थापनं करोमि स्वाहा। तण्डुलपुष्पकै चरसदीपसधूपपलार्घके धवल मंगल ज्ञानरवाङ्कुले जिनगृहे जिननाथमहं यजे। ॐ ह्रीं श्रीं क्लीं ऐं रं श्रीमद्गोमटेश बाहुबली परमजनदेवाय अनर्घ्यपदप्राप्ताय दिव्या अर्घ्यं निर्वपामिति स्वाहा। दिव्यध्वनिश्चामरदुदुम्बिरातपत्रं सत्प्रार्थहारिणि मकुलमालोत्पल्लक मालती चम्पकानां कुमदकुवदर कोद्यतीका केतकीनां जिनचरणं पुरस्ताञ्जलिं पामिः। मकुलमालोत्पल्लक मालती चम्पकानां कुमदकुवदर कोद्यतीका केतकीनां जिनचरणं पुरस्ताञ्जलिं पामिः। नमो सिद्धाणं नमो आयर्याणं नमो उवच्छायाणं नमो लोये सौवसहूर्णं। श्रीकण्डोद्भवकर्जमैः सुरुचुरैः कर्पूरचूर्णैः मिश्रैः। सम्मिश्रैरति गन्धीभिनदनदिकासारकुपादिभिः पातोभिः परिपूरितेन कल्मषैनार्थं तस्थितानात्मानां शान्त्यर्थं महाशान्तिमन्त्रं पठनैर्देवं जिनं स्नापयेम्। ओम काश्मीरा गुरुमलयादिक्षोधद्रव्यमिष्टनिर्णयिक्त स्वर्णरेणुयामान कंज किंजल्क पुंज पिंजरीतैर्विजित विलासाद्विलासिनी विलोललोचन जलज नीरज परिपूरितैः परिपूरित सकल जगद्ग्राण विवर बंधुर सौगंधैः अंधीकृता लिबिरस्तुत हेमकुंभं संधारितैर्विजित दीपदानगंधैः बंधुप्रभवभृतां हतगातिबन्धं गंधोदकै जिनपतिं स्नापयामि शान्तैः। ॐ ह्रीं श्रीं क्लीं ऐं अरहं वं मं हं सं तं पं वं मं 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 हं हं सं सं तं तं पं पं झं झं झिं झिं शिं शिं द्रां द्रां द्रीं द्रीं द्रावे द्राव्य नमो अर्हते भगवते श्रीमते परमपूज्य आचार्य श्री वर्धमान सागर जी महाराज नामदेशाणां तस्य चतुस्संगस्य क्षेत्र में उपस्थित समस्त त्यागी समूहस्य परमपूज्य स्वस्ति श्री श्रीमद् अभिनव चारुकीर्ति पंडिताचार्यवर्य भट्टारक पट्टाचार्यवर्य महास्वामीजीवर्नामदेशाणां गोष्ठिकोट्टंत उपस्थित समस्त शावक शावकी भव्यजनानां बेळगावी नगर निवासिनः मेघ सुंदर मीरज नामदेशाणां मीरज नगर निवासिनः शीतल अदगौड पाटील नामदेशाणां तस्य कुटुंबवर्गाणां बेळगावी नगर निवासिनः राजश्री कಳ್ಳಿಮಣಿ नामदेशाणां तस्य कुटुंबवर्गाणां बेळगावी नगर निवासिनः स्नोप्मिल कल्लिमणि नामदेशाणां तस्य कुटुंबवर्गाणां मीरज नगर निवासिनः नीरज संदीप पाटील नामदेशाणां तस्य कुटुंबवर्गाणां बेळगावी नगर निवासिनः निखिल अप्पा साव कಳ್ಳಿಮಣಿ नामदेशाणां तस्य कुटुंबवर्गाणां हुब्बಳ್ಳಿ नगर निवासिनः अमृत संतोष कुमार मुत्तिनार नामदेशाणां तस्य कुटुंबवर्गाणां बेळगावी नगर निवासिनः महावीर भाई बाबू पाटील नामदेशाणां राजू बाबू पाटील नामदेशाणां तस्य कुटुंबवर्गाणां कुंतुसागर महाराज नामदेशाणां तस्य चतुस्संगस्य मम अस्माकं पापं कंड कंड अनहन दह दह पच पच पचय पचय कुट कुट शीघ्र शीघ्र अर्हं जं वं वहः पहः अहः क्षां क्षीं क्षूं क्षें क्षौं क्षौं क्षं क्षः क्षीं रां ह्रीं ह्रूं रें रों रवं रं रहः ह्रीं द्रां द्रां द्रीं द्रीं द्रावे द्राव्य ठा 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 परमपूज्य आचार्य श्री वर्धमान सागर जी महाराज नामदेशाणां परमपूज्य कुंतुसागर महाराज नामदेशाणां तस्य चतुस्संगस्य परमपूज्य छोटे विद्यासागर जी महाराज नामदेशाणां तस्य चतुस्संगस्य गोष्ठ परमपूज्य अभिनव चारुकीर्ति पंडिताचार्यवर्य भट्टारक पट्टाचार्यवर्य महास्वामीजीवर नामदेशाणां गोष्ठिकोट्टंत समस्त शावक शावकी भव्यजनानां मम अस्माकं शांतिं करोतु कांतिं आविष्करोतु कल्याणं प्रादकरोतु सौभाग्यं संतनोतु आरोग्यं मातनोतु संपदं संपादयेतु विपदमसादयेतु यशो विकाशयेतु मनः प्रसादयेतु आयुर्द्रागयेतु श्रियं श्लाघयेतु शुद्धिं विशुद्धयेतु बुद्धिं विवर्धयेतु प्रश्नवायुं मुष्णातु अनभिमतं निवारयेतु मनोरथं परिपूरयेतु परमोत्सवमिदं परमपावनमिदं परममङ्गलमिदं स्वस्य स्वः ज्वीं क्ष्वीं सः असि स्वाहा। ओम नमो अर्ते भगवते श्रीमते श्रीमद ऋषभादि महति महावीर वर्धमान पर्यंतर चतुर्विंशति तीर्थंकराणां श्रीमद् बाहुबली परमजिनदेवाय श्रीमद् पार्श्वतीर्थंकराय रत्नत्रय अलंकृताय दिव्य तेजोमूर्तये नमः। प्रभामंडलमंडिताय द्वादशगणप्रविष्टिताय शुक्लध्यानाय पवित्राय स्वयंभुवे सिद्धाय बुद्धाय अनंत संसार चक्र परिमर्दनाय अनंत ज्ञानाय अनंत दर्शनाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय सत्यज्ञानाय सत्यभ्रमणे धरणेन्द्र पणामंडलमंडिताय उपसर्ग विनाशनाय घाति कर्म क्षयंकराय। शङ्कराय अजराय अमराय अभवाय परमपूज्य आचार्य श्री वर्धमान सागर जी महाराज नामदेशाणां तस्य चतुस्संगस्य ऐनापुर कुंससागर जी महाराज नामदेशाणां तस्य चतुस्संगस्य परमपूज्य स्वस्ति श्री चारुकीर्ति पंडिताचार्यवर्य भट्टारक पट्टाचार्यवर्य महास्वामीजीवर नामदेशाणां गोष्ठ ಕೊಟ್ಟಂತ ಸಮಸ್ತ ಶಾವಕ ಶಾವಕಿ ಭವ್ಯಜನಾನಾಂ ಬೆಳಗಾವಿ ನಗರ ನಿವಾಸಿನಃ ಮೇಘ ಸುಂದರ್ ವಿರಾಜ್ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಂ ಮೀರಜ್ ನಗರ ನಿವಾಸಿನ ಶೀತಲ್ ಅದಗೌಡ ಪಾಟೀಲ್ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಂ ಬೆಳಗಾವಿ ನಗರ ನಿವಾಸಿನ ರಾಜಶ್ರೀ ಕಳ್ಳಿಮಣಿ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಂ ಬೆಳಗಾವಿ ನಗರ ನಿವಾಸಿನ ಸ್ವಪ್ನಿಲ್ ಕಳ್ಳಿಮಣಿ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಂ ಮೀರಜ್ ನಗರ ನಿವಾಸಿನಃ ನೀರಜ ಸಂದೀಪ್ ಪಾಟೀಲ್ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಂ ಬೆಳಗಾವಿ ನಗರ ನಿವಾಸಿ ನಿಖಿಲ್ ಅಪ್ಪ ಸಾಲು ಕಳ್ಳಿಮಣಿ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಂ ಹುಬ್ಬಳ್ಳಿ ನಗರ ನಿವಾಸಿನಃ ಅಮೃತ ಸಂತೋಷ್ ಕುಮಾರ್ ಮುತ್ತಿನ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಂ ಬೆಳಗಾವಿ ನಗರ ನಿವಾಸಿನಃ ಮಹಾವೀರ್ ಬಾಬು ಪಾಟೀಲ್ ನಾಮದೇಶಾಣಂ ರಾಜು ಬಾಬು ಪಾಟೀಲ್ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಸಮಸ್ತ ಕುಟುಂಬವರ್ಗಾಣಂ ಉಪಸ್ಥಿತ ಸಮಸ್ತ ಶಾವಕ ಶಾವಕಿ ಭವ್ಯಜನಾನಾಂ ಮಮ ಅಸ್ಮಾಕಂ ಅಪಮೃತ್ಯುಂ ಚಿಂಚಿಂದ ಬಿಂದ ಹಂತು ಕಾಮಂ ಚಿಂಚಿಂದ ಬಿಂದ ಬಲಿಕಾಮಂ ಚಿಂಚಿಂದ ಬಿಂದ ಕ್ರೋಧಂ ಚಿಂಚಿಂದ ಬಿಂದ ಪಾಪಂ ಚಿಂಚಿಂದ ಬಿಂದ ವೈರಂ ಚಿಂಚಿಂದ ಬಿಂದ ವಾಯುಧಾರಣಂ ಚಿಂಚಿಂದ ಬಿಂದ ಅಗ್ನಿಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಶತ್ರುಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವೋಪಸರ್ಗಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವವಿಘ್ನಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವರಾಜಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಚೋರಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವದುಷ್ಟಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಸರ್ಪಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವವೃಶ್ಚಿಕಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಗ್ರಹಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಗಜಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಗೋಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಮಹಿಷ್ಯಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಾಜಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಗುಲ್ಮಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಶಿರೋರೋಗಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ಹೃದಯ ರೋಗಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಕುಷ್ಠರೋಗಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಕ್ಷಯರೋಗಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ಉದರ ರೋಗಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವರೋಗಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಸಸ್ಯಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಧಾನ್ಯಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ಫಲಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ಬೀಜಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ಪುಷ್ಪಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ಲತಾಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ವೃಕ್ಷಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ವಿಷಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ರಾಷ್ಟ್ರಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ದೇಶಮಾರಿಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವ ಕ್ರೂರ ರೋಗ ಭಯ ವೇತಾಳ ಶಾಕಿಣಿ ಡಾಕಿಣಿ ಭಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವವೇದನೀಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವಮೋಹನೀಯಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವೋಪಸ್ಮಾರಂ ಚಿಂಚಿಂದ ಬಿಂದ ಸರ್ವದುರ್ಭಗಂ ಚಿಂಚಿಂದ ಬಿಂದ ಓಂ ಸುದರ್ಶನ ಮಹಾರಾಜ ಚಕ್ರ ವಿಕ್ರಮ ಸತ್ವ ತೇಜ ಬಲ ಶೌರ್ಯ ವೀರ್ಯ ವಶಂ ಕುರು ಕುರು ಸರ್ವಜನಾನಂದಂ ಕುರು ಕುರು ಸರ್ವಭವ್ಯಾನಂದಂ ಕುರು ಕುರು ಸರ್ವಗೋಕುಲಾನಂದಂ ಕುರು ಕುರು ಸರ್ವಗ್ರಾಮ ನಗರ ಕೇಡ ಕವರ್ಡ ಮಂಟಪ ಪುತ್ತನ ದ್ರೋಣ ಮುಖ ಜನಾನಂದಂ ಕುರು ಕುರು ಅನಹನ ದಹ ದಹ ಪಚ ಪಚ ಪಚಯ ಪಚಯ ಕುಟ ಕುಟ ಶೀಘ್ರ ಶೀಘ್ರ ಸರ್ವ ವಶಮಾನೆಯ ಹುಂ ಪಟ್ ಸ್ವಾಹ. ಯತ್ಸುಖಂ ತ್ರಿಷು ಲೋಕೇಶು ವ್ಯಾಧಿ ವ್ಯಸನಂ ವರ್ಜಿತಂ ಅಭಯಂ ಕ್ಷೇಮರಾರೋಗ್ಯಂ ಸ್ವಸ್ತಿರಸ್ತು ವಿಧೇಯತೆ ಕಲ್ಯಾಣಮಸ್ತು ಕಪಿಲಾಭಿಮುಖಿ ಸುತಾಸ್ತು ದೀರ್ಘಾಯುರಸ್ತು ಕುಲಗೋತ್ರ ಸಮೃದ್ಧಿರಸ್ತು ಆರೋಗ್ಯಮಸ್ತು ವಿಮತಾರ್ಥ ಮನ ಪ್ರಾಪ್ತಿರಸ್ತು ಭದ್ರಂ ತವಾಸ್ತು ಜಿನ ಪುಂಗವ ಭಕ್ತಿರಸ್ತು. ಓಂ ನಮೋ ಅರ್ಹತೆ ಭಗವತೆ ಶ್ರೀಮತೆ ಶ್ರೀಮತ್ ಶಾಂತಿನಾಥಾಯ ಶಾಂತಿಕರಾಯ ಸರ್ವ ಪಾಪ ಪ್ರಣಾಶನಾಯ ಸರ್ವ ವಿಘ್ನೋಪದ್ರವ ನಿವಾರಣಾಯ ಸರ್ವ ಕ್ಷುದ್ರೋಪದ್ರವ ನಿವಾರಣಾಯ ಸರ್ವ ರೋಗೋಪಸರ್ಗ ವಿನಾಶನಾಯ ಸರ್ವ ಅಪಮೃತ್ಯು ವಿನಾಶನಾಯ ಓಂ ರಾಂ ಹ್ರೀಂ ರೋಂ ರೇಂ ರೋಂ ರವಂ ರಹ ಅಸಿಯಾವುಸ ಪರಮ ಪೂಜ್ಯ ಆಚಾರ್ಯ ಶ್ರೀ ವರ್ಧಮಾನ್ ಸಾಗರ್ ಜಿ ಮಹಾರಾಜ್ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಚತುಸ್ಸಂಗಸ್ಯ ಪರಮ ಪೂಜ್ಯ ಮುನಿಶ್ರೀ ಚೌಟಾ ವಿದ್ಯಾಸಾಗರ್ ಜಿ ಮಹಾರಾಜ್ ನಾಮದೇಶಾಣಂ ಪರಮ ಪೂಜ್ಯ ಐನಾಪುರ ಕುಂತು ಸಾಗರ್ ಜಿ ಮಹಾರಾಜ್ ನಾಮದೇಶಾಣಂ ತಸ್ಯ ಚತುಸ್ಸಂಗಸ್ಯ ಗೋಷ್ಠಿ ಕೊಟ್ಟಂತ ಉಪಸ್ಥಿತ ಸಮಸ್ತ ಶಾವಕ ಶಾವಕಿ ಭವ್ಯಜನಾನಾಂ ಮಮ ಅಸ್ಮಾಕಂ. बेळगावी नगर निवासिनः मेघसुंदर मीराज नामदेशाणं तस्य कुटुंबवर्गाणां मीरज नगर निवासिनः शीतल आदगोडा पाटील नामदेशाणं तस्य कुटुंबवर्गाणां बेळगावी नगर निवासी राजश्री कल्लिमणि नामदेशाणं तस्य कुटुंबवर्गाणां बेळगावी नगर निवासिनः स्वप्निल कल्लिमणि नामदेशाणं तस्य कुटुंबवर्गाणां मीरज नगर निवासिनः नीरजा संदीप पाटील नामदेशाणं तस्य कुटुंबवर्गाणां बेळगावी नगर निवासिनः निखिल अप्पासाब कल्लिमणि नामदेशाणं तस्य कुटुंबवर्गाणां हुब्बಳ್ಳಿ नगर निवासिनः अमृत संतोष कुमार मुत्तिना नामदेशाणां तस्य कुटुंबवर्गाणां बेळगावी नगर निवासिनः महावीर बाबू पाटील नामदेशाणां राजू बाबू पाटील नामदेशाणां तस्य कुटुंबवर्गाणां मम अस्माकं सर्व शांति कांति तुष्टि पुष्टि क्षेम कल्याण स्वायुरारोग्य भवन्तु स्वाहा। संपूजकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्रः करोतु शान्तिं भगवान् जिनेन्द्रः। क्षेमं सर्वप्रजानां प्रभवतु बलवान् धार्मिको भूमिपालः कालकाले च सुरुष्टिं वितरतु भगवान् व्याधियो यान्तु नाशं दुर्भिक्षं चोरमारी क्षणमपि जगतं भास्मभूज्जीवलोके जैनेन्द्रं धर्मचक्रं प्रसरतु सकतं सर्वसौख्यप्रदाये प्रध्वस्तगातिकर्माणां केवलज्ञानभास्कराः कुर्वन्तु जगत्शान्तिं ऋषभाध्याय जिनेश्वराणां। श्रीपौदनेशं पुरुदेवशूनं तुङ्गात्मकं तुङ्गगुणाभिनादं देवेन्द्र नागेन्द्र नरेन्द्र मुनीन्द्र वन्द्यं श्रीदोर्बलीशं महयानि भक्त्यः। ओम ह्रीं श्रीं क्लीं ऐं मरं श्रीमद्गोमटेश बाहुबली परमजिनदेवाय शान्तिमन्त्रपठनैर्देवं दिव्यमः अर्घ्यं निर्वपामिति स्वाहा। शान्तिं शान्तिदारां करो दिव्या परिपुष्पां जलं निर्वपामिति स्वाहा। आरती करुचो वीश जिनेश्वर आरती करुयाया आरती करुचो वीश जिनेश्वर आरती करुयाया। पहले नमना कैलासगिरिवरा पहले नमना कैलासगिरिवरा आदिनाथ भगवंत जिनेश्वर आरती करुयाय। दुसरी नमना सम्मेदगिरिवरा दुसरी नमना सम्मेदगिरिवरा विश्वनाथ भगवंत जिनेश्वर आरती करुयाया।